श्रीवाराही अष्टोत्तरशतनामावलिप्रारम्भे ॐ वराहवदनायै नमः। ॐ वाराह्यै नमः। ॐ वररूपिण्यै नमः। ॐ क्रोडाननायै नमः। ॐ कोलमुख्यै नमः। ॐ जगदाम्बायै नमः। ॐ तारुण्यै नमः। ॐ विश्वेश्वर्यै नमः। ॐ शङ्किन्यै नमः। ॐ चक्रिण्यै नमः। ॐ खड्गशूलगदाहस्तायै नमः। ॐ मुसलधारिण्यै नमः। ॐ हलसकादिसमायुक्तायै नमः। ॐ भक्तानाम् अभयप्रदायै नमः। ॐ इष्टार्थदायिन्यै नमः। ॐ घोरायै नमः। ॐ महाघोरायै नमः। ॐ महामायायै नमः। ॐ वार्ताल्यै नमः। ॐ जगदीश्वर्यै नमः। ॐ अन्धे अन्दिन्यै नमः। ॐ रुन्दे रुन्दिन्यै नमः। ॐ जम्बे जम्बिन्यै नमः। ॐ मोहे मोहिन्यै नमः। ॐ स्तम्भे स्तम्भिन्यै नमः। ॐ देवेश्यै नमः। ॐ शत्रुनाशिन्यै नमः। ॐ अष्टभुजायै नमः। ॐ चतुर्हस्तायै नमः। ॐ उन्मत्तभैरवाङ्कस्तायै नमः। ॐ कपिललोचनायै नमः। ॐ पञ्चम्यै नमः। ॐ लोकेश्यै नमः। ॐ नीलमणिप्रभायै नमः। ॐ अञ्जनाद्रिप्रतीकासायै नमः। ॐ सिंहारूढायै नमः। ॐ त्रिलोचनायै नमः। ॐ श्यामलायै नमः। ॐ परमायै नमः। ॐ ईशान्यै नमः। ॐ नीलायै नमः। ॐ इन्दीवरसन्निभायै नमः। ॐ गणस्तनसमोपेतायै नमः। ॐ कपिलायै नमः। ॐ कलात्मिकायै नमः। ॐ अम्बिकायै नमः। ॐ जगद्धारिण्यै नमः। ॐ भक्तोपद्रवनाशिन्यै नमः। ॐ सगुणायै नमः। ॐ निष्कलायै नमः। ॐ विद्यायै नमः। ॐ नित्यायै नमः। ॐ विश्ववसंकर्यै नमः। ॐ महारूपायै नमः। ॐ महेश्वर्यै नमः। ॐ महेन्द्रितायै नमः। ॐ विश्वव्यापिन्यै नमः। ॐ देव्यै नमः। ॐ पशूनाम् अभयङ्कर्यै नमः। ॐ कालिकायै नमः। ॐ भयदायै नमः। ॐ बलिमांसः महाप्रियायै नमः। ॐ जयभैरव्यै नमः। ॐ कृष्णाङ्गायै नमः। ॐ परमेश्वरवल्लभायै नमः। ॐ सुधायै नमः। ॐ स्तुत्यै नमः। ॐ सुरेशान्यै नमः। ॐ ब्रह्मादिवरदायिन्यै नमः। ॐ स्वरूपिण्यै नमः। ॐ सुराणाम् अभयप्रदायै नमः। ॐ वराहदेहसम्भूतायै नमः। ॐ श्रोणीवारालसे नमः। ॐ क्रोधिन्यै नमः। ॐ नीलास्यायै नमः। ॐ शुभदायै नमः। ॐ अशुभवारिण्यै नमः। ॐ शत्रूणां वाक्स्तम्भनकारिण्यै नमः। ॐ शत्रूणां गतिस्तम्भनकारिण्यै नमः। ॐ शत्रूणां मतिस्तम्भनकारिण्यै नमः। ॐ शत्रूणाम् अक्षिस्तम्भनकारिण्यै नमः। ॐ शत्रूणां मुखस्तम्भिन्यै नमः। ॐ शत्रूणां जिह्वास्तम्भिन्यै नमः। ॐ शत्रूणां निग्रहकारिण्यै नमः। ॐ शिष्टानुग्रहकारिण्यै नमः। ॐ सर्वशत्रुक्षयङ्कर्यै नमः। ॐ सर्वशत्रुसाधनकारिण्यै नमः। ॐ सर्वशत्रुविद्वेषणकारिण्यै नमः। ॐ भैरवीप्रियायै नमः। ॐ मन्त्रात्मिकायै नमः। ॐ यन्त्ररूपायै नमः। ॐ तन्त्ररूपिण्यै नमः। ॐ पीठात्मिकायै नमः। ॐ देवदेव्यै नमः। ॐ श्रेयस्कर्यै नमः। ॐ चिन्तितार्थप्रदायिन्यै नमः। ॐ भक्तालक्ष्मीविनाशिन्यै नमः। ॐ सम्पत्प्रदायै नमः। ॐ सौख्यकारिण्यै नमः। ॐ बाहुवाराह्यै नमः। ॐ स्वप्नवाराह्यै नमः। ॐ भगवत्यै नमः। ॐ ईश्वर्यै नमः। ॐ सर्वाराध्यायै नमः। ॐ सर्वमयायै नमः। ॐ सर्वलोकात्मिकायै नमः। ॐ महिषासनायै नमः। ॐ बृहद्वाराह्यै नमः। इति श्रीवाराह्यष्टोत्तरशतनामावलि सम्पूर्णम्।